अभिवादे अहम् अस्मिरिचा अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन् अथ वार्ताः। प्रधानमंत्री नरेन्द्र मोदी अष्ट राज्यानां विपणीनां राष्ट्रीय कृषि विपणी वैद्युत आणविक मञ्चेन सह संयोजन व्यवस्थां देशस्य कृषये महत्वपूर्ण पदक्षेपत्वेन अवर्णयत्। तेनोदीरितं यत् अनेन कृषकाः व्यापारिणः उपभोक्तारश्च लाभान्विताः भविष्यन्ति। प्रधानमंत्री बाबा साहेब भीमराव अम्बेडकरस्य जयन्ती अवसरे गतदिने नवदिल्ल्यां विद्युत आणविक विपणी मञ्चस्य शुभारम्भं व्यदधात्। डॉक्टर भीमराव अम्बेडकरस्य सपाद शततमी जयन्ती अवसरे प्रधानमंत्रिणा गतदिने ग्रामोद्यात भारतोदय अभियानस्य शुभारम्भो विहितः। अवसरेस्मिन् तेनोदीरितं यत् देशस्य विकासः पञ्च वा पञ्चाशत् नगराणां विकासेन उत वा उद्योगपतिभिः नैव भवितुं शक्नोति, अपितु सतत विकासेन ग्रामेषु आधारभूत सौविध्यानां दृढीकरणं भविष्यति। दुर्बल वर्ग्याणां सबलीकरणं समेत्य डॉक्टर अम्बेडकरस्य विचारान् परिचर्चयन् असौ अवदत् यत् कतिपय वर्षाणि यावत् तस्य विचाराः उपेक्षिताः। दिल्ल्यां सम विषम वाहन योजनायाः द्वितीय भागः अद्य प्रारभते। दिल्ल्यां समेधमानं प्रदूषणं न्यूनीकर्तुम् अद्य प्रभृति अस्य मासस्य 300 दिवस पर्यन्तं योजनेयं प्रवर्तिष्यते। दिल्ली परिवहन मंत्री गोपाल रायः असूचयत् यत् जनानां समस्याः दूरीकर्तुं व्यापक प्रबन्धाः विहिताः सन्ति। देशस्य विभिन्नेषु भागेषु भगवतः रामस्य जन्मोत्सवः रामनवमी पर्व अद्य सोल्लासम् आमान्यते। हिन्दू परम्परायां रामनवमी पर्वणः विशिष्ट महत्त्वं विद्यते। ऐषमः रामनवमी अवसरे पुष्य नक्षत्रेण सह बुधादित्य योगस्य विशिष्ट सम्मेलनं वर्तते। कतिपयानां वर्षाणाम् अनन्तरं विशिष्ट योगोऽयम् आपन्नोऽस्ति। अवसरेऽस्मिन् बृहद् संख्यायां जनाः मन्दिरेषु अर्चनां कुर्वन्ति। संप्रति द्रुतवार्ताः। वित्त मंत्री अरुण जेटली अब्रवीत यत् भारतस्य प्रवर्तमाना प्रतिशतं सार्ध सप्त मितात्मिका वृद्धिमितिः अपेक्षित मानकानुरूपं पर्याप्ता नैव अस्ति। देशे भद्रतर वृद्धिमितेः संभावना विद्यते। प्रधानमंत्री गतदिने मुंबय्यां त्रिदिवसीयं सामुद्रिक भारत सम्मेलनम् उद्घाटितवान्। सम्मेलनेऽस्मिन् एकचत्वारिंशत् देशाः सहभागम् आवहन्ति। जम्मू कश्मीर मुख्यमंत्री महबूबा मुफ्ती गतदिने भाजपा अध्यक्षम् अमित शाहम् अमिलत्। मुख्यमंत्री पदभार ग्रहणानन्तरं श्रीशाहेन तस्याः प्रथमं मेलनम्। जम्मू कश्मीरे हण्डवारायाम् आततेः अनन्तरम् उपत्यकायां कतिपयेषु क्षेत्रेषु विधिव्यवस्थां सन्धारयितुं द्वितीयेऽपि दिने प्रतिबन्धः प्रवर्तितः। मंगलवासरे विरोधप्रदर्शनावधौ सुरक्षाबलैः विहिते व्यवहारे चत्वारो जनाः मृताः आसन्। पाकिस्तानाधिकृत कश्मीरस्य कतिपयेषु भागेषु पाकिस्तान विरोधि प्रदर्शनं विहितम्। वृत्त्यवसर प्रदाने भेदभावमभिलक्ष्य स्थानीय युवभिः पाकिस्तान प्रशासनं विरुद्ध्य प्रदर्शनम् आचरितम्। प्रशासनेन इन्दिरा गान्धी राष्ट्रिय कला केन्द्र समितिः पुनः संघटिता। संस्कृति मन्त्रालयस्य विज्ञप्त्यां निगदितं यत् प्रथित पत्रकारः राम बहादुर रायः अस्याः अध्यक्षत्वेन नियोजितोऽस्ति। पश्चिम बंगाल मुख्यमंत्रिणे ममता बनर्जिने नैर्वाचनिक आचार संहितायाः उल्लंघनार्थं निर्वाचन आयोगेन सूचना प्रेषिता अस्ति। अस्य मासस्य सप्तदशे दिनांके समायोज्यमानानां मतदानानां सज्जतां समीक्षितुं निर्वाचन आयोगस्य दलम् एकं कोलकातायां वर्तते। अम्बेडकरस्य जयन्त्यवसरे ओडिशा प्रशासनेन गतदिने स्वीय लोकप्रिये आहार योजनायाः द्वितीय चरणस्य शुभारम्भो विहितः। गतदिने राज्यस्य विभिन्नेषु जनपदेषु शतं नूनम् आहार केन्द्राणि आरब्धानि। केरल मुख्यमंत्री उमान चांडी केरल प्रशासनेन आग्नेय क्रीडनकेषु पूर्ण प्रतिबन्धं प्रवर्तितुं निराकृतवान्। पोतिंगल अग्निकाण्डे त्रयोदशाधिकशतं जनाः मृताः, अपि च भूयोऽपि सार्धत्रिशतं जनाः व्रणिताः आसन्। पञ्चविंशतितमायां सुल्तान अजलान शाह हॉकी स्पर्धायाः रॉबिन लीग चक्रे भारतम् अद्य मलेशिया देशं सम्मुखीकरिष्यति। साम्प्रतम् अङ्कतालिकायां भारतं तृतीयस्थाने विराजते। वार्ता संस्करणमेतत् सम्पद्यते धुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।